मिताङ्गी सन्निसन्नासीदब्जै निजकरकमलत्वलेखनी पुस्तकत्वा सकल विभो सिद्धौ पातु वागदेवता न एष सचन्द्रगन्ध पुष्पं ॐ नमः। ॐ नमः भगवादिनी सरस्वती देव्यै नमः। इदं गन्धं नमः भगवादिनी सरस्वती देव्यै नमः। तत्पुष्पं नमः भगवादिनी सरस्वती देव्यै नमः। एष धूप दीप स भाग सोपकर्ण नैवेद्यं नमः भगवादिनी सरस्वती देव्यै नमः। अनाक्षाचमुनिजलं नमः भगवादिनी सरस्वती देव्यै नमः। ॐ नमः ॐ नमः ईश सचन्दनगन्ध पुष्पं पुष्पाञ्जलि ॐ नमः भगवादिनी सरस्वती देव्यै नमः। ॐ नमः ॐ सरस्वती महाभागे विद्ये कमललोचने विद्यारूप विशालक्षे विद्यां देहि नमः स्तुते एते गन्धपुष्पे ॐ नमः पुस्तकेभ्यो नमः। एष सचन्दनगन्ध पुष्पं नमः पुस्तकेभ्यो नमः। एष धूप दीप स भाग सोपकर्ण नैवेद्यं नमः पुस्तकेभ्यो नमः। अनार्थ आचमनजलं नमः पुस्तकेभ्यो नमः। एते गन्धपुष्पे ॐ नमः साधार सहित लेखनीभ्यो नमः। एष धूप दीप स भाग सोपकर्ण नैवेद्यं नमः मत्साधार सहित लेखनीभ्यो नमः। पनार्थ आचमनजलं नमः मत्साधार सहित लेखनीभ्यो नमः। एते गन्धपुष्पे ॐ नमः ग्रामस्थ सर्वाभ्य देवदेवीभ्यो नमः। एष धूप दीप स भाग सोपकर्ण नैवेद्यं नमः ग्रामस्थ सर्वाभ्य देवदेवीभ्यो नमः। पनार्थ आचमनजलं नमः ग्रामस्थ सर्वाभ्य देवदेवीभ्यो नमः। ॐ नमः सरस्वती महाभागे विद्ये कमललोचने विद्यारूपे विशालक्षी विद्यां देहि नमः स्तुते। ॐ भूर्भुवस्सु तस्य भर्गो देवस्य धीमहि धियो न प्रचोदयात्। ॐ विष्णु विष्णु।